द्विनवतितमः सर्गः भरद्वाजामन्त्रणम् ततस्तां रजनीं द्युष्य भरतस्स परिच्छदः कृतातिथ्यो भरद्वाजं कामादभिजगामः तं ऋषिपुरुषव्याघ्रं प्रेक्ष्य प्राञ्जलिमागतम् हुताग्निहोत्रो भरतं भरद्वाजोऽभ्यभाषत कच्चिदत्र सुखा रात्रिः तवास्मद्विषये गता समग्रस्ते जनः कच्चित् आतिथ्ये शंसमे नघ तमुवाचाञ्जलिं कृत्वा भरतोऽभिप्रणम्य च आश्रमादभिनिष्क्रान्तं ऋषिमुत्तमतेजसं सुखोषितोऽस्मि भगवन् समग्रबलवाहनः तर्पितः सर्वकामैश्च सामात्यो भगवं स्त्वया अपेतक्लमसन्तापाः सुभिक्षा सुप्रतिश्रयाः अपि प्रेष्यानुपादाय सर्वे स्म सुसुखोषिताः आमन्त्रयेऽहं भगवन् कामं त्वां ऋषिसत्तम समीपं प्रस्थितं भ्रातुः मैत्रेणेक्षस्व चक्षुषा आश्रमं तस्य धर्मज्ञ धार्मिकस्य महात्मनः आचक्ष्वकतमो मार्गः कियानिति च शंसमे इति पृष्टस्तु भरतं भ्रातृदर्शनलालसम् प्रत्युवाच महातेजाः भरद्वाजो महातपाः भरतार्धतृतीयेषु योजनेष्वजने वने चित्रकूटो गिरिस्तत्र रम्यनिर्धरकाननः उत्तरं पार्श्वमासाध्य तस्य मन्दाकिनी नदी पुष्पितद्रुमसञ्चन्ना रम्यपुष्पितकानना अनन्तरं तत्सरितः चित्रकूटश्च पर्वतः तयोपन्नकुटीतात तत्र तौ वसतो ध्रुवं दक्षिणेनैव मार्गेण सव्यदक्षिणमेव वा गजवाजिरथाकीर्णां वाहिनीं वाहिनीपते वाहयस्व महाभाग ततो द्रक्ष्यसि राघवं प्रयाणमिति तच्छ्रुत्वा राजराजस्य योषितः हित्वा यानानि यानार्हाः ब्राह्मणं पर्यवारयन् वेपमाना कृशादीना सह देव्या सुमित्रया कौसल्या तत्र जग्राह कराभ्यां चरणौ मुनेः असमृद्धेन कामेन सर्वलोकस्य गर्हिता कैकेयी तस्य जग्राह चरणौ सव्यपत्रपा तं प्रदक्षिणमागम्य भगवन्तं महामुनिम् अदूरात् भरतस्यैव तस्थौ दीनमनास्तदा ततपप्रच्छ भरतं भरद्वाजो दृढव्रतः विशेषं ज्ञातुमिच्छामि मातॄणां तव राघव एवमुक्तस्तु भरतः भरद्वाजेन धार्मिकः उवाच प्राञ्जलिर्भूत्वा वाक्यं वचनकोविदः यामि मां भगवन् दीनां शोकानशनकर्षितां पितुर्हि महिषीं देवीं देवतामिव पश्यसि एषा तं पुरुषव्याघ्रं सिंहविक्रान्तगामिनं कौसल्या सुषुवे रामं धातारमदितिर्यथा अस्या वामभुजं
श्लिष्टायैषा तिष्ठति दुर्मनाः इयं सुमित्रा दुःखार्ता देवी राज्ञश्च मध्यमा कर्णिकारस्य शाखेव शीर्णपुष्पावनान्तरे एतस्यास्तौ सुतौ देव्याः कुमारौ देववर्णिनौ उभौ लक्ष्मणशत्रुघ्नौ वीरौ सत्यपराक्रमौ यस्या कृते नरव्याघ्रौ जीवनाशमितो गतौ राजा पुत्रविहीनश्च स्वर्गं दशरथो गतः क्रोधनामकृतप्रज्ञां दृप्तां सुभगमानिनीम् ऐश्वर्यकामां कैकेयीम् अनार्यामार्यरूपिणीं ममैतां मातरं विद्धि नृशंसां पापनिश्चयां यतो मूलं हि पश्यामि व्यसनं महदात्मनः इत्युक्त्वा नरशार्दूलः बाष्पगद्गदया गिरा सनिशश्वासतां राक्षः नागक्रुद्ध इव श्वसन् भरद्वाजो महर्षिस्तं ब्रुवन्तं भरतं तथा प्रत्युवाच महाबुद्धिः इदं वचनमर्थवत् न दोषेणावगन्तव्या कैकेयी भरतत्वया रामप्रव्राजनं ह्येतत् सुखोदर्कं भविष्यति देवानां दानवानां च ऋषीणां भावितात्मनां हितमेव भविष्यद्धि रामप्रव्राजनादिह अभिवाद्य तु संसिद्धः कृत्वा चैनं प्रदक्षिणम् आमन्त्र्य भरतसैन्यं युज्यतामित्यचोदयत् ततो वाजिरथान् युक्त्वा दिव्यान् हेम परिष्कृतान् अध्यारोहत् प्रयाणार्थी बहून् बहुविधो जनः गजकन्या गजाश्चैव हेम कक्ष्या पताकिनः जीमूता इव घर्मान्ते सघोषा सम्प्रतस्थिरे विविधान्यपि यानानि महान्ति च लघूनि च प्रययुस्सु महार्हाणि पादैरेव पदातयः अथ यान प्रवेकैस्तु कौसल्या प्रमुखा स्त्रियः रामदर्शनकाङ्क्षिण्यः प्रययुर्मुदितास्तदा चन्द्रार्कतरुणाभासां नियुक्तां शिबिकां शुभाम् आस्थाय प्रययौ श्रीमान् भरतः सपरिच्छदः सा प्रयाता महासेना गजवाजिरथाकुला दक्षिणां दिशमावृत्य महामेघ इवोत्थितः वनानि तु व्यतिक्रम्य जुष्टानि मृगपक्षिभिः गङ्गाया परवेणायां गिरिष्वपि नदीषु च सा सम्प्रहृष्टद्विपवाजियोधा वित्रासयन्ती मृगपक्षिसङ्घान् महद्वनं तत्प्रतिगाहमाना रराजसेना भरतस्य तत्र इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्याकाण्डे भरद्वाजामन्त्रणं नाम द्विनवतितमः सर्गः।